लोकान्तरधनपत्रम्। धनाढ्यः कश्चन व्यापारी कदाचित् चिन्तामग्नो जातः। मया आर्जितात् मेरुतुल्यात् सम्पाद्यात् कथं किञ्चिद्वा धनं परलोकं प्रति नयामि, येनाहं तत्रापि सुखी भवेयम् इत्येव तस्य चिन्ता। समस्यायाः उत्तरं नैव प्राप्तम्। सः एकदा समाधानाय स्वकीयमित्रम् अपृच्छत्, कथं मम वित्तं परलोकपर्यन्तं भद्रं नेष्यामि इति। तत्श्रुत्वा तस्य विवेकी सुहृत् तं पृष्टवान्, यदि अमेरिकादेशं गमिष्यसि तर्हि कथं धनं नेष्यसि? इत एव मम धनं परिवर्त्य डालर् धनपत्राणि नेष्यामि। यदि जापानदेशं गमिष्यसि तर्हि मम रूप्यकाणि अत्रैव परिवर्तनं कृत्वा तद्देशस्थानि धनपत्राणि नेष्यामि। तर्हि परलोकयात्रार्थं तदेव करणीयम्। पुण्यम् इति किञ्चन धनपत्रं तत्र विनिमये अस्ति, जीवनकाले तत् सम्पाद्य नेतुं शक्यते भवान्। मित्रवचनस्य सारांशं गृहीत्वा व्यापारी ततः निर्गतवान्।